श्रीमन्नारायणीयं दशकं 99 वेदस्तुतिः। विष्णोर्वीर्याणि को वा कथयतु धरणे कश्च रेणून्मिमीते यस्यैवाङ्घ्रित्रयेण त्रिजगदभिमितं मोदते पूर्णसम्पत् योऽसौ विश्वानि दत्ते प्रियमिह परमं धाम तस्याभियायां तद्भक्ता यत्र माध्यन् त्यमृतरसमरन् दस्य यत्र प्रवाहः आद्यायाशेषकर्त्रे प्रतिनिमिषन वीणाय भर्त्रे विभूतेः भक्तात्मा विष्णवे यः प्रदिशति हविरादीनि यज्ञार्चनादौ कृष्णाद्यं जन्मयो वा महदिह महतो वर्णयेत् सोऽयमेव प्रीतः पूर्णो यशोभिः त्वरितमभिसरेत् प्राप्यमन्ते पदं ते स्तोतारः कवीन्द्राः तमिह खलु यथा चेतयद्वे तथैव व्यक्तं वेदस्य सारं प्रणुवत जननोपात्तलीलाकथाभिः जानस्तश्चास्य नामान्यखिलसुखकरानीति सङ्कीर्तयध्वं हे विष्णो कीर्तनाद्यैः तव खलु महतः तत्त्वबोधं भजेयम् विष्णो कर्माणि सम्पश्यत मनसि सदा यैस्य धर्मान् बध्नात् यानीन्द्रस्यैष भृत्यः प्रियसख इव च व्यातनोत्क्षेमकारी वीक्षन्ते योगसिद्धाः परपदमनिशं यस्य सम्यक् प्रकाशं विप्रेन्द्राजागरूकाः कृतबहुनुतयो यच्च निर्वासयन्ते नो जातो जायमानोऽपि च समधिगतस्त्वन्महिं नोऽवसानं देवः श्रेयांसि विद्वान् प्रतिमुहुरपि ते नाम शंसामि विष्णो तं त्वां संस्तौमि नानाविधनुति वचनैः अस्य लोकत्रयस्यापि ऊर्ध्वं विभ्राजमाने विरचितवसतिं तत्र वैकुण्ठलोके आपसृष्ट्यादिजन्याः प्रथममयि विभो गर्भदेशे ददुस्त्वां यत्र त्वय्येव जीवाः जलशयनहरे सङ्गता ऐक्यमापन् तस्याजस्य प्रभोते विनिहितमभवत् पद्ममेकं हि नाभौ दिक्पत्रं यत्किलाहुः कनकधरणिभृत् कर्णिकं लोकरूपम् हे लोका विष्णुरेतद्भुवनमजनयत्तन्न जानीत यूयं युष्माकं ह्यन्तरस्थं किमपि तदपरं विद्यते विष्णुरूपं निहारप्रख्यमाया परिवृतमनसो मोहिता नामरूपैः प्राणप्रीत्येकतृप्ताः चरतमकपराः हन्तनेच्छा मुकुन्दे मूर्ध्नामक्ष्णां पदानां वहसि खलु सहस्राणि सम्पूर्य विश्वं तत्प्रोत्क्रम्यापि तिष्ठन् परिमितविवरे भासि चित्तान्तरेऽपि भूतं भव्यं च सर्वं परपुरुष भवान् किञ्च देहेन्द्रियादिषु आविष्टोऽप्युद्गतत्वात् अमृतसुखरसं चानुभुङ्क्षे त्वमेव यत्तु त्रैलोक्यरूपं दददपि च ततो निर्गतोऽनन्तशुद्ध ज्ञानात्मा वर्तसे त्वं तव खलु महिमा सोऽपितावान् किमन्यत् स्तोकस्ते भाग एवाखिल भुवनतया दृश्यते त्र्यंशकल्पम् भूयिष्ठं सान्द्रमोदात्मकमुपरि ततो भाति तस्मै नमस्ते।
अव्यक्तं ते स्वरूपं दुरधिगमतमं तत्तु शुद्धैकसत्त्वं व्यक्तं चाप्येतदेव स्फुटममृतरसां बोधिकल्लोलतुल्यं सर्वोत्कृष्टामभीष्टां तदिह गुणरसे नैव चित्तं हरन्तीं मूर्तिं ते संश्रयेऽहं पवनपुरपते पाहि मां सर्वरोगात् नारायण अखिलगुरो भगवान् नमस्ते।